Welcome to EPG Pathashala. EPG Pathashalayaं Bhavatam Samesham Hardam Swagatam Vyaharami. Aham B.V. Venkataramanah Karnataka Samskrita Vishwavidyalaye Sahacharya Padamalankurvanah Bhavatam Puratah Lakhumanjusha Granthastham Shakti Prakaranam Adhikruptya Kinchidupasthapayitum atra agatosmi. प्रिय छात्राः, संकेत ग्रह प्रक्रियाख्य शीर्षकः पाठः एकं विषयम् अवलम्ब्य न प्रवृत्तः अपितु प्रासंगिकान् विषयान् बहून् अवलम्ब्य आसीदिति भवता ज्ञातप्रायमेव। तद्वत् प्रकृतपाठोऽपि प्रायशः तत्समकक्षे पतति। शक्ति प्रकरणम् अधिकृत्य प्रवृत्तेषु चतुर्षु पाठेषु मुख्यतया ज्ञातव्याः ज्ञाताश्च अंशाः के इति वक्तव्याश्चेत् शक्तिस्वरूपं तद्ग्राहकं शब्दार्थयोर्मध्ये विद्यमानं तादात्म्यम् इत्येतदुभयमेव। अन्यत् सर्वमपि प्रासंगिकमिव मम भाति। तथा च मतान्तरोक्तरीत्या ईश्वरेच्छा इति वा बोधजनकत्वसामर्थ्यमेव वा शक्तिः इति न वक्तुं शक्यते। अपितु पदपदार्थयोर्मध्ये विद्यमानः वाच्यवाचकभावापरपर्यायः सम्बन्ध एव शक्तिः। सा च शक्तिः शब्दार्थयोर्मध्ये विद्यमानतादात्म्येन गृह्यते। तच्च तादात्म्यम् अध्यासगम्यम् इति वस्तुतः मूलविषयसम्बद्धाः विषयाः, मूलप्रकरणसम्बद्धाः विषयाः। प्रकृते पाठेऽपि मूलविषयसम्बद्धः कश्चन विषयः शब्दार्थसम्बन्धविषये त्रयः पक्षाः इति विषयः कश्चन प्रस्तूयते प्रकृते पाठे। अन्यत् सर्वं प्रासंगिकमेव ग्रन्थे उक्तं, पाठे अस्मिन् तत् प्रासंगिकमेव चर्च्यते च। तस्मात् पाठोऽयमपि विगतपाठसमकक्षो भवति इति मया प्रतिज्ञातम्। इदानीम् अस्य पाठस्य शीर्षकं शब्दार्थसम्बन्धविषये पक्षत्रयम् इति मया प्रदत्तम्। एतत् शीर्षकं वीक्ष्य पाठस्यास्य मुख्योद्देश्यं किमिति भवता अनुमातुं शक्यते। तथापि इदानीमेवमुक्तरीत्या अयम् एक एव विचारः मूलभूतविषयसम्बद्धः अर्थात् शक्तिसम्बद्धः विचारः। यतोहि शब्दस्य अर्थेन सह विद्यमानसम्बन्धशक्तिरिति वैयाकरणसिद्धान्तः। अतः शब्दार्थसम्बन्धविषये इति पक्षत्रयमस्ति, तत् मूलभूतविचारसम्बद्धमिति तद्बोधनमस्य पाठस्य उद्देश्यम् इति कथने बाधकं किमपि नास्ति। किन्तु अत्रापि विगतपाठवत् न केवलं तावदेव बोध्यते, अपितु प्रसङ्गसङ्गत्या तत्त्वमस्यादिवाक्यविचारः अस्माकं पामराणां ब्रह्मज्ञानं भवति न वा, यदि भवति चेत् श्रुतिविरोधोऽस्ति वा न वा इत्याद्यनेके विचाराः वेदान्तशास्त्रसम्बद्धा अपि पाठेऽस्मिन् बोध्यन्ते। तस्मात् तत्सर्वस्य बोधनमपि पाठस्यास्य उद्देश्यमेव। अत्रापि पाठे प्रासंगिकस्य वेदान्तविचारस्य अधिकस्य सत्वात् अयमपि पाठः विगतपाठसमकक्षः इति मया पूर्वमेव प्रतिज्ञातम्। न तु बोध्यांशे साम्यमस्ति इति भ्रमितव्यम्। विगतपाठसमकक्षः इत्युक्ते तत्र यः बोध्यांशः अत्रापि स एव बोध्यः अंशः इति न भ्रमितव्यम्। अतु प्रासंगिकविचारबाहुल्यसाम्यमादाय विगतपाठसमकक्षः इति मया प्रतिज्ञातं तावदेव। इदानीं यथा अस्मिन् पाठे वक्ष्यमानेषु अनेकेषु विषयेषु प्रासंगिकेषु प्रथमम् अंशं पश्यामः।
తత్వమసీతి వాక్యే తాదాత్మ్యసమర్థనం. తత్వమసీతి వాక్యే తాదాత్మ్యసమర్థనం ఇది వాక్యం శ్రుత్వైవ సమేషాం సంశయ స్యాత్ యత్ శక్తినిరూపణపరే ప్రకరణే తత్వమసీతి వేదాంతవాక్యస్య కః సంబంధః తత్ర తాదాత్మ్యవిచారస్య చ కా సంగతిః ఇతి. యద్యపి తత్వమసీతి వాక్యం వేదాంతవాక్యం వస్తుతః తద్విచారస్య ప్రకృతప్రకరణస్య చ సంబంధో నాస్तीव భాతి, తథాపి సూక్ష్మతయా విచార్యమాణే తస్యాపి ప్రకృతపాఠేన కథంచిత్ సంబంధః కల్పయితుం శక్యః. అతఏవ నాగేశేన అయం విచారः అత్రానీతః. కా సంగతిరితి చేత్ ఉచ్యతే ఏతావతా ప్రబంధేన విశిష్య విగతేన పాఠేన చ అస్మాభిః కిం ప్రతిజ్ఞాతం కించ జ్ఞాతం భవతా ఇత్యుక్తే శబ్దార్థయోర్మధ్యే తాదాత్మ్యమస్తి తదేవ తాదాత్మ్యం శక్తిగ్రాహకమితి తచ్చ తాదాత్మ్యం వస్తుతో అభేదఘటితం చేదపి దోషో నాస్తి పదే ఇవ వాక్యేపి శక్తిరస్తి వాక్యవాక్యార్థయోరపి తాదాత్మ్యమస్తి ఇత్యాదికం భవతా పూర్వం జ్ఞాతం. ఏవమస్మాభిరవబుద్ధే సతి ఆశంకా భవతి యత్ తత్వమసీతి వాక్యస్య అఖండే బ్రహ్మణి తాత్పర్యం ఇది స్వీక్రియతే వేదాంతిభిః. ఏవంచ తత్వమసీతి వాక్యేన ప్రతిపాద్యం కిమితి చేత్ అఖండం బ్రహ్మ ఇత్యుచ్యతే. వాక్యస్య తు పదార్థ సంసర్గావగాహి బోధజనకత్వాత్ పదార్థ సంసర్గరూప అఖండార్థ బోధకత్వాత్ తరి పదార్థ సంసర్గరూప సఖండార్థ బోధకత్వాత్ పరస్పరం విరుద్ధయోః వాక్య బ్రహ్మణోః కథం తాదాత్మ్యం సంగచ్ఛేత ఇది ప్రశ్నः ఇదానీమత్ర ఉత్థితः. యది తత్ర తాదాత్మ్యం నాస్తి స్వీక్రియేత తదా శబ్దార్థయోః సర్వత్ర తాదాత్మ్యమస్తి వైయాకరణ సిద్ధాంతభంగः స్యాత్. స్వీకారే తు పరస్పరం విరుద్ధయోః కథం తాదాత్మ్యం స్యాత్ ఇది వ్యాఘాతः. అతః తత్వమసీతి వాక్యే కః సిద్ధాంతః ఇది వేదాంత సంబద్ధమపి వాక్యం ప్రకృత ప్రకరణ సంగతమితి విచారోయం నాగేశేన అత్రానీతః. అస్తు ఏతావతా ఆక్షేపస్తు ప్రదర్శితः. తత్వమసీతి వాక్యే వాక్యస్య ప్రతిపాద్య బ్రహ్మణస్య చ కథం తాదాత్మ్యం ప్రతిపాదనీయం ఇది ఆక్షేపస్తు ప్రదర్శితः. కిం సమాధేయం తత్వమసీతి స్థలే ఇది చేద్ ఉచ్యతే పదార్థ సంసర్గబోధకం హి వాక్యం ఇది స్వీకారే ఏషా ఆపత్తిః. తత్వమసీతి వాక్యస్య సంసర్గరూప సఖండార్థ ప్రతిపాదకత్వాత్ ప్రతిపాద్యస్య బ్రహ్మణస్య చ అఖండత్వాత్ విరుద్ధయోః కథం తాదాత్మ్యం ఇది ప్రశ్నः ఉదేతి. కింటు నాస్మాభిः సంసర్గార్థ ప్రతిపాదకం వాక్యం ఇది వాక్యలక్షణం స్వీక్రియతే అపితు తాత్పర్య విషయీభూతార్థబోధకం హి వాక్యం ఇది వాక్యలక్షణం స్వీక్రియతే. తథా చ వేదాంతానాం సమేషాం అఖండే బ్రహ్మణ్యేవ తాత్పర్యేణ తత్వమసీతి వాక్యస్యాపి అఖండ బ్రహ్మపరత్వాత్ ఉభయోః యుజ్యతే తాదాత్మ్యం. అపి చ వైయాకరణనయే వాక్యస్యాపి నిత్యత్వాత్ నిత్యయోః బ్రహ్మవాక్యయోః తాదాత్మ్యమితి స్వీకారే బాధకం కిమపి నాస్తి. అస్తు తాత్పర్య విషయీభూతార్థబోధకత్వమేవ వాక్యత్వం అస్తు వేదాంతానాం అఖండే బ్రహ్మణి తాత్పర్యం తథాపి తత్వమసీతి వాక్యస్య బ్రహ్మణశ్చ తాదాత్మ్యం నైవ సంగచ్చతే. యతో హి తత్వమసీతి వాక్యస్య బ్రహ్మపరత్వాభావాత్ ఇది చేత్ మైవం తత్వమసీతి వాక్యస్యాపి బ్రహ్మబోధకత్వం వర్తతే. తత్ కథమితి చేత్ తత్ర శ్రుతస్య తత్ ఇతి పదస్య సర్వజ్ఞత్వాది విశిష్టాత్మా అర్థః, త్వం ఇతి పదస్య అల్పజ్ఞత్వాది విశిష్టాత్మా అర్థః. ఉభయోః
अभेदेन सामानाधिकरण्येन निर्देशायोगात् विशेषणांशस्य परित्यागं कृत्वा केवलं विशेष्ये शुद्धचिति तात्पर्यं कल्प्यते तद्वाक्यस्य। तस्माद्वाक्यस्य प्रतिपाद्यस्य च उभयोरपि ब्रह्मपरत्वात् युज्यते तादात्म्यं उभयोरिति नैव वैयाकरणसिद्धान्तभङ्गप्रसङ्गः। मया पूर्वमेव निवेदितं यत् पाठोऽयमपि पूर्वपाठवत् प्रासङ्गिकविचारपूर्णः इति। इदानीं पुनरन्यं प्रासङ्गिकं विचारमुपस्थापयति नागेशः। एतावता तत्त्वमसीति वाक्यस्य ब्रह्मणश्च तादात्म्यं युज्यते इति निरूपिते सति श्रोतॄणां जिज्ञासा उदेति यत् तत्त्वमसीति वाक्यस्य ब्रह्मणश्च तादात्म्यस्वीकारे अस्मदादीनाम् अल्पज्ञानानां संसारे निरतानाञ्च तत्त्वमसीति वाक्यग्रहोऽस्तीत्यत्र नास्ति विवादः। तथा सति तदभिन्नस्य तत्तादात्म्यापन्नस्य ब्रह्मणश्च ग्रहोऽपि स्यात्। एवं वाक्यब्रह्मणोः तादात्म्यस्यापि ग्रहः स्यात् इति आक्षेपः। तम् आक्षेपं परिहर्तुम् इदं प्रासङ्गिकं विचारान्तरम्। तत्त्वमसीति वाक्यस्य ब्रह्मणश्च तादात्म्ये सत्यपि न अस्मदादीनां ब्रह्मबोधो वा तद्ग्रहो वा जायते। यतोहि ब्रह्मज्ञानार्थं वेदान्तिनां प्रक्रिया इत्थं वर्तते। मनसैवेदमाप्तव्यं नेह नानास्ति किञ्चन मृत्योः सह मृत्युमाप्नोति य इह नानेव पश्यति। मनसैवेदमाप्तव्यं नेह नानास्ति किञ्चन मृत्योः सह मृत्युमाप्नोति य इह नानेव पश्यति इति उपनिषन्मन्त्रः। ब्रह्मातिरिक्तं किञ्चिन्नास्ति इति तस्य सारः। एवञ्च एतन्मन्त्रार्थमननेन शमदमादिसाधनसम्पन्नस्य पुरुषस्यैव ब्रह्मबोधो जायते न अस्मदादिसाधारणस्य इति वेदान्तप्रक्रिया। बाधकप्रमाणनिरास साधकप्रमाण उपन्यासरूपयुक्तिभिरनुचिन्तनं हि मननमित्यभिधीयते। अंतरिन्द्रियनिग्रहः शमः बहिरिन्द्रियनिग्रहः दमः। एवञ्च एतादृशमननविशिष्टस्य अंतरिन्द्रियनिग्रह बहिरिन्द्रियनिग्रह विशिष्टस्य च पुरुषस्यैव ब्रह्मबोधो भवति। अतः वाक्येन सह तादात्म्यापन्नत्वमात्रेण न अस्मदादीनां ब्रह्मबोधापत्तिः। वाक्यस्य ब्रह्मणश्च तादात्म्ये अस्मदादीनामपि पुरुषाणां ब्रह्मबोधः स्यात् इति आपत्तौ तत्परिहाराय कश्चन उपायः प्रदर्शितः। स च उपायः तदैव संगच्छते यदा वाक्यात् ब्रह्मबोधापत्तेः सम्भवे सति। आपत्तेः सम्भवे सत्येव खलु परिहाराय प्रयासः कार्यः, किन्तु आपत्तिरेव नैव सम्भवति। यतोहि वेदान्तिनये ब्रह्म तावत् अवेद्यम् इति स्वीकृतम्। ब्रह्मणः वेद्यत्वस्वीकारे निर्धर्मके ब्रह्मणि ज्ञानविषयत्वरूपधर्मप्रसङ्गः। अतो ब्रह्म अवेद्यम् इति तेषां सिद्धान्तः। अत्र न केवलं निर्धर्मके ब्रह्मणि धर्मप्रसङ्ग इति मात्रमापत्तिः, अपि तु अवेद्यमित्यत्र श्रुतयोऽपि वर्तन्ते। तथा हि श्रुतिः कथयति अदृष्टो द्रष्टा अश्रुतश्रोता इति। द्रष्टा ब्रह्म अदृष्टः चाक्षुषा विषयः, श्रोता ब्रह्म अश्रुतः श्रावणा विषय इति च। एवमेव अन्यापि श्रुतिः कथयति यत् यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति। यतो ब्रह्मणः वाचः निवर्तन्ते ब्रह्म न प्राप्नुवन्ति इति ब्रह्मवाचामगोचर इत्यर्थः। एवञ्च ब्रह्मणः अवेद्यत्वे सति तत्त्वमसीति वाक्यप्रतिपाद्यं ब्रह्म तेन ब्रह्मणा सह तादात्म्यं वाक्यस्य तस्मादस्मदादीनामपि ब्रह्मबोधापत्तिः स्यात् इत्यापत्तिः कथं युज्येत?
తత్వమసీతి వాక్యజన్య బుద్ధౌ కథం వా బ్రహ్మ విషయస్యాత్ ఏన వాక్యశ్రవణమాత్రేణ అస్మదాదీనామపి బ్రహ్మబోధ స్యాదిత్యాపాదయితుం శక్యేత ఇది చేత్ అత్ర విషయే వేదాంతినాం ప్రక్రియా సమ్యగవగంతవ్యా తథా హి బ్రహ్మ ద్వివిధం అవిద్యావృతం అవిద్యయా అనావృతం చేతి ఆవృతస్యైవ బ్రహ్మణః అవిద్యానివృత్త్యర్థం తత్వమస్యాది వాక్యజన్యజ్ఞాన విషయత్వం స్వీక్రియతే యాః శ్రుతయః వర్తంతే అదృష్టో ద్రష్టా ఇత్యాదికం తాః సర్వా అపి శ్రుతయః అనావృత శుద్ధ బ్రహ్మ విషయక పరాః ఏవంచ అనావృత బ్రహ్మణః వాక్యజన్యబోధ విషయత్వం అస్మదాదీనామపి స్యాదిత్యాపప్తిః తత్పరిహారాయ పూర్వోక్తః ప్రయాసః ఇతి న కశ్చిద్ దోషః. పూర్వోక్తః ప్రయాసో నామ ఇదానీం యదుక్తం మననాది శమదమాది సాధన సంపన్నస్యేవ పురుషస్య బ్రహ్మబోధః న అస్మదాదీనామితి యః ప్రయాసః ఉక్తః స అత్ర స్మర్తవ్యః. ఏవంచ వాక్యశ్రవణమాత్రేణ తత్తాదాత్మ్యాపన్నస్య బ్రహ్మణోపి బోధ స్యాదిత్యాపప్తౌ వేదాంత ప్రక్రియామనుసృత్య అతిశుద్ధచిత్తస్యైవ బ్రహ్మబోధో భవతి నతు అన్యేషామితి పరిహారస్తు ప్రదర్శిత ఏవ. కింటు అస్మిన్ ఆక్షేపే పక్షాంతరమపి సూచయతి నాగేశः. కిమర్థం పక్షాంతరం సూచయతి ఇత్యాదికమిదానీం పశ్యామः. తత్వమసీతి వాక్యస్య పదార్థ సంసర్గరూప సఖండార్థ ప్రతిపాదకత్వాత్ తత్ప్రతిపాద్యస్య బ్రహ్మణశ్చ అఖండత్వాత్ పరస్పరం విరుద్ధయోః కథం తాదాత్మ్యం. తాదాత్మ్యనంగీకారే తు శబ్దార్థయోస్తాదాత్మ్యమితి వైయాకరణ సిద్ధాంత భంగ స్యాత్ ఇది ఆపత్తౌ నాగేశేన కథంచిద్ వేదాంత ప్రక్రియామాశ్రిత్యైవ పరిహారః ప్రదర్శితः. వేదాంతవాక్యానాం అఖండే బ్రహ్మణ్యేవ తాత్పర్యం కల్పనీయమితి తాత్పర్య విషయీభూతార్థబోధకత్వం హి వాక్యత్వం అతః తత్వమస్యాది వాక్యానామపి అఖండ బ్రహ్మబోధకత్వాత్ ఉభయోస్తాదాత్మ్యం యుజ్యతే ఇతి. కింటు అత్ర యది వ్యవహారావస్థాయాం వేదాంతిభిరపి వ్యవహారమార్గేణైవ పదార్థకల్పనయా వాక్యార్థో బోద్ధవ్య ఇతి పదానాం సఖండార్థబోధకత్వమేవ ఇతి యది ఉచ్యేత తదా సఖండార్థబోధకస్య వాక్యస్య తత్ప్రతిపాద్యస్య అఖండస్య బ్రహ్మణశ్చ తాదాత్మ్యాసంగతిరితి మూలాక్షేపः తథైవ తిష్టతి. అతః తద్విషయే నాగేశः పునః పక్షాంతరముపస్థాపయతి. స చ పక్షः ఇత్థం వర్తతే. తత్వమసీతి వాక్యస్య వ్యవహారమార్గమనుసృత్య సఖండార్థబోధకత్వమేవ స్వీకుర్మః. అఖండార్థబోధకత్వస్వీకారే ఖలు వ్యవహారమార్గవిరోధः. అతో వ్యవహారమార్గమనుసృత్య తత్వమస్యాది వాక్యాత్ సంసర్గావగాహి బోధ ఏవ స్వీక్రియతే నతు నిర్వికల్పరూప అఖండబోధः. తర్హి తత్వమస్యాది వాక్యాత్ అఖండస్య ప్రతీతిర్భవతీతి సిద్ధాంతస్య కా గతిరితి చేత్ అఖండబోధస్తు మానసః నతు తత్వమస్యాది వాక్యజన్యబోధ విషయః అఖండం బ్రహ్మ ఇది ఏకః పక్షः. అస్మిన్నపి పక్షే కించిద్ అస్వారస్యం వర్తతే. తద్ధి అస్వారస్యం అఖండస్య మానసబోధ విషయత్వే తత్వమస్యాది వాక్యమేవ అఖండ బ్రహ్మ ప్రత్యక్షం జనయతీతి సిద్ధాంతభంగ స్యాత్. అతః ఏతమపి పక్షముపేక్ష్య పక్షాంతరం ప్రదర్శయతి నాగేశः. తత్వమస్యాది వాక్యస్య అఖండార్థబోధకత్వస్వీకారే వ్యవహారమార్గవిరోధः. సఖండార్థబోధకత్వం స్వీకృత్య అఖండస్య మానసబోధవిషయత్వస్వీకారే తత్వమసీతి వాక్యమేవ బ్రహ్మబోధం జనయతీతి సిద్ధాంతవిరోధः. అతః నాగేశः మధ్యే మార్గమనుసృత్య అన్యమేవ పరిహారం కథయతి యత్ వాక్యం తావత్ వ్యవహారమార్గమనుసృత్య సంసర్గావగాహి బోధమేవ జనయతి. కింటు నేహ నానాస్తి కించనేత్యాది వాక్య సహకారేణ తత్ త్వం ఇది పదయోః
अल्पज्ञत्वादिधर्मोपलक्षितेषु शक्तिः स्वीक्रियते तथा च तेन वाक्येन उपलक्षितस्यैव बोधो जायते न तु विशेषणविशिष्टस्य उपलक्षणञ्च उपलक्ष्यांशप्रतीतिविषयतानिरूपितावच्छेदकतनाश्रयत्वे सति तदंशे अवभासमानम् उपलक्षणम् इत्युच्यते। उपलक्ष्यांशप्रतीतिः या वर्तते तद्विषयता निरूपित अवच्छेदकता अनाश्रयत्वे सति तदंशे अवभासमानम्। अतः अल्पज्ञत्वादिधर्माणाम् उपलक्षणतया स्वीकारात् तेषां प्रतीति विषयतावच्छेदकत्वमेव नास्तीति अखण्डार्थे एव तात्पर्यं पर्यवस्यति। अतो व्यवहारमार्गमनुसृत्य सखण्डार्थबोधकत्वमपि स्वीकृतमिति पर्यवसन्नम्। अस्यैव वाक्यस्य अखण्डे पर्यवसानात् तत्त्वमसीति वाक्यमेव अखण्डबोधकमिति सिद्धान्तोऽपि रक्षितः स्यात् इति प्रासङ्गिकविचाराः समाप्ताः। इदानीं मुख्यम् अंशं प्रति आगच्छामः। शब्दार्थसम्बन्धे पक्षत्रयमिति अमुमेव अंशमादाय अस्माभिः पाठस्य शीर्षकमपि निर्णीतम्। पदपदार्थयोर्मध्ये विद्यमानः सम्बन्धविशेषः वाच्यवाचकभावापरपर्यायः शक्तिरिति नागेशसिद्धान्तः। स च सम्बन्धविशेषः शब्दार्थयोर्मध्ये विद्यमानेन तादात्म्येन ज्ञाप्यत इति विस्तरेण नागेशेन प्रतिपादिते सति तत्र कश्चन आक्षेपो जातः यत् तत्त्वमसीति वाक्यस्य तत्प्रतिपाद्यस्य च कथं तादात्म्यम् इति। एवं प्रसङ्गवशादुद्भूतमाक्षेपं परिहृत्य इदानीं पुनः प्रकृतविषयसम्बद्धमाधारीकृत्य शङ्कामुत्थापयति नागेशः यत् शब्दार्थयोर्मध्ये तादात्म्ये सति तन्मूलकतयैव इति तयोर्मध्ये विद्यमाने सम्बन्धे सति अर्थस्य भेदे तत्तादात्म्यापन्न शब्दा अपि भिद्यन्ते इति शब्दानां भेदः स्यात् इति। अत्र प्रश्ने नागेशः त्रीन् पक्षान् प्रदर्शयति। तत्र प्रथमः पक्षः अर्थभेदात् शब्दभेदः, अर्थभेदे सति शब्दोऽपि भिद्यते। द्वितीयः पक्षः अर्थभेदे तादात्म्यभेद एव न तु शब्दभेदः इति। तृतीयः पक्षः अर्थभेदे सत्यपि न तादात्म्यभेदः नापि शब्दभेदः इति। एकैकं पक्षमिदानीं सोदाहरणं पश्यामः। अत्र प्रथमः पक्षः वर्तते अर्थभेदे शब्दभेदः इति। यदि अर्थभेदे सति तत्तादात्म्यापन्न शब्दोऽपि भिद्यते तर्हि नानार्थकस्थलेषु अर्थानां बाहुल्यात् तद्भेदेन शब्दानामपि भेदः सिद्ध्येत्। तथा सति एकोऽयं शब्दः नानार्थकः इत्यभिप्रायकस्य स्वरूपसूत्रस्थभाष्यस्य असङ्गतिः। तत् कथं परिहर्तव्यमिति चेत् वस्तुतः शब्दानां भेद एव स्वीक्रियते। शब्दानां भेदे सत्यपि एकोऽयं शब्दः इति व्यवहारस्तु केवलं समानानुपूर्वीकत्वरूपसाजात्यमात्रेण, यथा साजात्यमात्रेण तानेव शालीन् वयं भुञ्ज्महे इति व्यवहारः तद्वत्। एवञ्च शब्दार्थसम्बन्धविषये यत् पक्षत्रयमस्तीति प्रतिपादितं तत्रयं प्रथमः पक्षः अर्थभेदे सति तत्तादात्म्यापन्नस्य शब्दस्यापि भेद इति। अत्र पक्षे साधकं प्रमाणं महाभाष्यमस्ति। तद्यथा हलोऽनन्तरासंयोगिति सूत्रे भाष्ये मध्ये नदीपर्वतादीनां सत्त्वेपि अनन्तरशब्दप्रयोगदर्शनात् व्यवहितेऽपि संयोगसंज्ञा प्राप्नोति इत्याशङ्क्य ग्रामोऽयं बह्वर्थः इत्यारभ्य तद्यः सारण्यके ससीमके वर्तते तमभिसमीक्ष्यैतत् प्रयुज्यते अनन्तराविमौ ग्रामौ इति प्रतिपादितम्। तस्य भाष्यस्य पूर्णस्य कः आशयः इदानीम् अप्रकृतः।
प्रकृतविचारस्य सम्बद्धं भाष्यम् एतावदेव। तद्यः सारण्यके ससीमके वर्तते तमभिसमीक्ष्य तत्प्रयुज्यते अनन्तराविमो ग्रामो इति। तत्र ग्रामशब्दः बह्वर्थे वर्तते, किन्तु प्रकृते यः सारण्यके ससीमके वर्तते सः ग्रामशब्दः अत्र विवक्षितः इति तद्यः सारण्यके ससीमके इति प्रतिपादनेन ग्रामशब्दः भिन्न एव, ग्रामशब्दः अन्य एवेति स्पष्टं प्रतिपादितम्। अतः इदं भाष्यवचनं पक्षस्यास्य साधकम्। द्वितीयः पक्षः वर्तते अर्थभेदेपि तादात्म्यभेद एव न तु शब्दभेदः। केचन तावत् शब्दरूपस्य शक्त्याश्रयस्य ऐक्ये अर्थभेदे सति शब्दे विद्यमानस्य अर्थतादात्म्यस्यैव भेदः सिद्ध्यति न तु शब्दस्यापि भेदः इति वदन्ति। अयं विद्यमाने पक्षत्रये द्वितीयः पक्षः। अर्थभेदे सत्यपि तादात्म्यस्यैव भेदः न तु शब्दस्य इत्यत्र सुन्दरम् उदाहरणं प्रस्तुवन्ति एते। आम्रफलम् एकं चेदपि तत्र रूपरसगन्धादीनां तादात्म्यं दृश्यते, तच्च तादात्म्यम् एकस्मिन्नेव फले दृश्यते। गुणसमुदायो द्रव्यम् इति मते आम्रफले अनेकप्रकारकरूपरसादीनाम् उपलम्भात् तैः सह यथा रूपादीनां भिन्नं भिन्नं तादात्म्यं तथा एकस्मिन्नेव शब्दे अर्थभेदात् भिन्नानि तादात्म्यानि शब्दैक्यञ्च। अस्मिन् पक्षे अर्थभेदेपि न शब्दभेदः अनेक शब्दव्यक्तिकल्पनायां गौरवात्। तस्मात् एकस्मिन् वृन्ते यथा अनेकानि फलानि उद्भवन्ति तथा एकस्मिन्नेव शब्दे नानार्थसम्बन्ध इति भावः। अस्य च द्वितीयपक्षस्यापि तदेव महाभाष्यवाक्यं संवादि अपि वर्तते। तद्यथा हलोऽनन्तरासंयोग इति सूत्रे भाष्ये मध्ये नदीपर्वतादीनां सत्त्वेपि अनन्तरशब्दप्रयोगदर्शनात् व्यवहितेऽपि संयोगसंज्ञा प्राप्नोतीत्याशङ्क्य ग्रामोऽयं बह्वर्थः अस्ति शालासमुदाये वर्तते। तद्यथा ग्रामो दग्ध इति अस्ति वडपरिक्षेपे वर्तते तद्यथा ग्रामं प्रविष्ट इति प्रतिपादितम्। तेन च भाष्येन स्पष्टं लभ्यते एक एव ग्रामशब्दः भिन्नेषु भिन्नेषु अर्थेषु प्रयुक्त इति। तत्र तद्यः सारण्यके ससीमके इति भाष्येन सारण्यके विद्यमानस्य ग्रामशब्दस्य यत् अन्यत्वं प्रतीयते तत् अर्थगतं भेदं तत्र शब्दे आरोप्य उपपादनीयः तावदेव। यतोहि अयं पक्षः अर्थभेदेपि शब्दाभेद इति पक्षः। तस्मात् तत्पक्षे तद्यः सारण्यके ससीमके इति भाष्यात् ग्रामशब्दस्य यदि भिन्नत्वम् आपाततः प्रतीयते किन्तु वस्तुतः नाङ्गीकर्तव्यम् अस्मिन् पक्षे। अतः कथम् उपपादनीयम्? अर्थगतं भेदम् आरोप्य तत्र भेदः प्रतिपादितः इत्येव तत्र प्रतिपादनीयम्। नो चेत् किं स्यात्? ग्रामोऽयं बह्वर्थः इति बह्वर्थत्वप्रतिपादकभाष्येण सह विरोधः स्यात्। तस्मात् अस्मात् भाष्यबलात् किं ज्ञायते? अर्थभेदे शब्दभेदः इति लभ्यते। अर्थभेदेपि शब्दाभेदः तादात्म्याभेदश्च इति त्रिषु पक्षेषु अन्तिमः पक्षः। अस्यापि पक्षस्य साधकं महाभाष्यवचनं वर्तते। तथा हि स्वरूपसूत्रे भाष्ये सूत्रारम्भसमर्थनसमये प्रत्यर्थं शब्दनिवेशः इति कञ्चन न्यायं प्रदर्श्य तत्र प्रत्यर्थमित्यस्य विग्रहवाक्यं किमिति विचारः आरब्धः। तत्र अर्थौ प्रति प्रत्यर्थं शब्दनिवेशः इति अर्थानर्थान् प्रति प्रत्यर्थम् इति प्रत्यर्थं शब्दनिवेशः कार्यः इति विग्रहद्वयं प्रदर्शितम्। तेन च विग्रहेण ज्ञायते द्वयोरर्थयोः बोधनाय एकः शब्दः निवेश्यः इति। बहूनामर्थानां बोधनायापि एक एव शब्दः निवेश्यः इति।
तेन च स्पष्टं यत् अर्थभेदेऽपि शब्दाभेद इति एवञ्च पक्षत्रयमपि भाष्ये एव सूचितम् इति लभ्यते। प्रियछात्राः, एतत् पाठस्य इदानीम् अन्तिमं मुख्यम् अंशं पश्यामः, सङ्केतबाहुल्यप्रदर्शनम् इति। शक्तिग्राहकनिर्णय इति द्वितीये पाठे एव अस्माभिः प्रतिपादितं यत् शक्तिग्राहकाः व्याकरणकोशाप्तवाक्येतिरीत्या अनेके वर्तन्ते इति। तेषु तादात्म्यमिति अन्यतमम्। तदधिकृत्य शक्तिप्रकरणे नागेशेन विचारितः। एतावत्पर्यन्तं तादात्म्यमधिकृत्य बहवः विचाराः उपस्थापिताः। यथा तादात्म्यस्य ग्राहकं किं भवति, तद्ग्राहके अभ्यासे किं प्रमाणमस्ति, तादात्म्यस्वरूपं किं, शब्दार्थयोस्तादात्म्यस्वीकारे तत्त्वमसीति वाक्यानां का गतिः इत्यादि विचाराः तादात्म्यमधिकृत्य प्रवृत्ताः। अन्ते तादात्म्यविचारं समापयन् नागेशः नानाविधसङ्केताः वर्तन्ते, तानि सर्वाण्यपि शक्तिग्राहकान्येव, न तु तादात्म्यमात्रं शक्तिग्राहकमिति भ्रमितव्यम् इति उपसंहरति अत्र पाठे। तथा हि संकेतो बहुविधो नाम अस्मात् पदात् अयमर्थो बोद्धव्य इति ईश्वरेच्छारूपः संकेतः कश्चन। अयमेतच्छक्यः अत्रास्य शक्तिः, अस्य शब्दस्य इदमर्थजातमभिधेयम्, अस्येदं नामधेयम्, अभ्यासमूलकं तादात्म्यं यत् अयं गौरिति इत्येवं रीत्या बहुविधाः संकेताः वर्तन्ते। एवं विधेषु बहुषु संकेतेषु अयं गौरिति अध्यासमूलकं तादात्म्यमेव शक्तिनियामकमिति नास्ति निर्बन्धः। सर्वविधानां संकेतानां शक्तिग्राहकत्वं वर्तते। एतैः ज्ञापितायाः शक्तेः पदपदार्थयो सम्बन्धत्वेन रूपेण बोधनियामकत्वम् इत्येतावानेव सिद्धान्तः। एतेषां संकेतानामेव साक्षात् बोधनियामकत्वं भवतु इति तु आक्षेप्तुं नैव शक्यते। तथा सति येषां संकेतानां वृत्त्यन्तरत्वापत्तिः स्यादित्यादि दूषणानि चतुर्थे पाठे एव निरूपितानि वर्तन्ते, जिज्ञासुभिः ततो द्रष्टव्यानि। एवञ्च प्रियछात्राः, एतावत्पर्यन्तमधीतस्य अस्य पाठस्य सारं सिंहावलोकनन्यायेन पश्यामः। अस्यापि पाठस्य सारकथने किञ्चित् क्लेशोऽस्ति। यतो हि विगतपाठवदेकं विषयमवलम्ब्य न प्रवृत्तः। शब्दार्थयोः तादात्म्यमिति स्वीकारे तत्त्वमसीति वाक्यस्य सखण्डार्थबोधकत्वात् तत्प्रतिपाद्येन ब्रह्मणा सह कथं तादात्म्यं स्यादिति आक्षेपे बहुभिः प्रकारैः समाधानानि प्रदर्शितानि। अनन्तरं प्रसङ्गवशात् तत्त्वमसीति वाक्यजन्यबोधविषयत्वं कथं ब्रह्मणः स्यात्, तस्य अवेद्यत्वादित्याक्षेप्य अनावृतब्रह्मणे एव अवेद्यत्वं, मायावृतब्रह्मणस्तु वाक्यजन्यबोधविषयत्वं स्वीकर्तुं शक्यते इति तस्यापि प्रासङ्गिकाक्षेपस्य समाधानं प्रदत्तम्। एवमेव शब्दार्थयोः तादात्म्यस्वीकारे सर्वेषाम् अस्मदादीनामपि महावाक्यं श्रुतवतां तत्तादात्म्यापन्नब्रह्मणो बोधः स्यात् यो अनुभवविरुद्धः इत्याक्षिप्य तत्र वेदान्तप्रक्रियामनुसृत्य परिहारः कृतः। अन्ते तावत् शब्दार्थतादात्म्यविषये विद्यमानाः पक्षाः सोदाहरणं निरूपिताः। कथं महाभाष्यवचनात् पक्षत्रयमपि सिद्ध्यति इति निरूपितम्। ये ते अस्य पाठस्य मुख्यांशाः सारभूताः भवता अवबुद्धा इति विश्वस्य अस्मात् पाठात् विरम्यते। नमस्कारः।